वृत्ति व्यापार दिने दिने अभिवृद्धि वृद्ध्यर्थं सकाल वर्ष प्राप्ति द्वारा समस्त लोक कल्याण सिद्ध्यर्थं मम जातकरीत्या गोचाररीत्या अंगग्रह भावग्रह संवत्सरग्रह मासग्रह पक्षग्रह दिनग्रह होरग्रह वशाश्च ये ये ग्रहाः अरिष्ट स्थानेषु शुभफल प्राप्त्यर्थं मासे मासे प्रयुक्त संकष्टहर चतुर्थी पर्वदिनकाले सायंकाल समये श्री सिद्धि बुद्धि समेत वरसिद्धि विनायक स्वामी देवता संपूर्ण अनुग्रह कटाक्ष सिद्ध्यर्थं समस्त विघ्न निवारणार्थं अन्योन्य सहायेन संभवित द्रव्येण संभवित उपचारेण दिव्य कल्याण మహోత్సవాఖ్యం అహం కరిష్యే. భగవాన్ నక్షత్రం తీసుకోండి. ఆడవాళ్ళు.